ೂತ ವಿಭೂತೆಯೋಗಂಚ ಮಮ ಯೋ वेत्ति ಯೋಗೇನ युज्यतेनात्र ಸಂಶಯ ಮೊದಲನೇ ಚರಣದಲ್ಲಿ ಅನುಸ್ವಾರಗಳ ಉಚ್ಚಾರಣೆ ಕಡೆ ಗಮನ ಕೊಡಬೇಕು ಏತಾವ್ ಇಲ್ಲಿ ನಾಸಿಕಾವ ಏತಾವ್ विभूते इलि नासिक य विभूते योगञ्च इलि च वर्गद अनुनासिक योगञ्च एता विभूते योगञ्च मम यो वेत्ति वेत्ति अल वेत्ति मम यो, यो वेत्ति तत्त्वतः म्पेन योगेन न ह्रस्व योगेन युज्यते युमेले मेले आघात ते दीर्घ युज्यते नात्र संशयः नोडोण पूर्ति श्लोक मूलगीतया प्रकार एता विभूति योगं च मम यो वेत्ति तत्त्वतः सोविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभवो मत्तस्सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः अहं सर्वस्य प्रभवो अहं सर्वस्य प्रभवो सर्वस्यನಲ್ಲಿ 보면은 आघात यमेले ಕೂಡ ಆಘಾತ ಬರಬೇಕು ಯಾಕಂದ್ರೆ ಮೂರನೇನ ಶಬ್ದ ಪ್ರಭವೋ ಪ್ರ ಸಂಯುಕ್ತ ಅಕ್ಷರದೊಂದಿಗೆ ಪ್ರಾರಂಭ ಆಗತಾ ಇದೆ ಅದಕ್ಕಾಗಿ सर्वस्य ಪ್ರಭವೋ ಅಹಂ सर्वस्य ಪ್ರಭವೋ मत्तत् सर्वं ಪ್ರವರ್ತತೇ मत्त्स इ मतस् अल मत्तस्तके तद्वतु मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते माम इति मत्वा मम मेले आघात मत्वा भजन्ते माम बुधा धामः प्रणदीर्घ बुधा भावसमन्विताः नोडोणा पूर्तिश्लोक अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तश्च मा नित्यन् तुष्यन्ति च रमन्ति च मच्चित्ता मद्गतप्राणा मच्चित्ता ಶಬ್ದದಲ್ಲಿ ಚೆ ಚದ್ವತ್ತು ತೆ ತದ್ವತ್ತು ಬಂದಿದೆ ಮತ್ ನೈಸರ್ಗಿಕ ಆಘಾತದ ಸಹ ಹೇಳಬೇಕು ಈ ಶಬ್ದ ಮತ್ ಚಿಚಿತ್ತ ಮುಂದೆ ಮದ್ಗತ ನಂತರ ಅರ್ಧದ ಮದ್ ಗತ ಪ್ರಾಣ ಗತ ತ ಪೂರ್ತಿ ಮೇಲೆ ಆಘಾತ ಗತ ಪ್ರಾಣ ಶಬ್ದ ಇದೆ मद्गतप्राणा मदुल्ने चरण मच्चित्ता मद्गतप्राणा बोधयन्तः परस्परं बोध ध महाप्राण रस्व बोधयन्तः परस्परं कथयन्तश्च मा ಕಥಯಂತಶ್ಚ ಯಂತಶ್ಚ ಆಘಾತಗಳ ಮೇಲೆ ಗಮನ ಕೊಡಬೇಕು ಕಥೆಯಂತಶ್ಚ ಮಾನಿತ್ಯ ಕೊನೆ ಚರಣ ತುಷ್ಯಂತಿ ಚರಮಂತಿ ಚ ಕೊನೆ ಚರಣದಲ್ಲಿ ಗಮನಿಸಿ ಎಲ್ಲ ಅಕ್ಷರಗಳು ರಸ್ವ ಆದ ಕಾರಣ ಮಧ್ಯದಲ್ಲಿ ಯಾವುದೇ ಅಕ್ಷರದ ಮೇಲೆ ದೀರ್ಘಕಾಲದವರೆಗೂ ನಿಲ್ಬಾರ್ದು तुष्यन्ति चिति य अक्षर दीर्घमाबारुष्यन्ति च रमन्ति च गळु अक्षरस्व तुष्यन्ति च रमन्ति चिति बरोणा पूर्ति श्लोक प्राणा बोधयन्तः परस्परम् कथयन्तश्च मा नित्यन्तुष्यन्ति च